श्रीमद्भागवतं चतुर्थस्कन्धः अध एकादशोऽध्यायः 25 श्लोकः। स एव विश्वं सृजति स एवावति हन्ति च अताभिः अनहङ्कारा नाजते गुणकर्मभिः एष भूतानि भूतात्मा भूतेशो भूतभावनः सशक्त्या मायया युक्तः सृजत्यत्ति च बाधि च तमेव मृत्युम् अमृतं ताददैवं सर्वात्मनो वेगे जगत्परायणं यस्मै बलिं विश्वसृजो हरन्ति भावो यथा वै नसिदामयन्द्रिताः य पञ्चवर्षो जननीं तं विकाय मातु सपत्न्या वचसा भिन्नमर्मा वनं कदस्तपसा प्रत्यकक्षमाराध्यलेभे मूर्ध्निपदं त्रिलोक्याः तमेन मङ्गात्मनि मुक्तविग्रहे व्यपाश्रितं निर्गुणमेकमक्षरम् आत्मानमन्विच्य विमुक्तमात्मदृक् यस्मिन्निदं वेद वशत्प्रीतीयते त्वं प्रत्यगात्मनि तदा भगवत्यनन्त आनन्दमात्र उपपन्न समस्तदक्षौ भक्तिं विदाय परमां सनैकैरविद्या ग्रन्थिं विभेदित्यसि ममाकमिति प्ररूढं संयच्च रोषं भद्रं ते प्रतीपं श्रेयशाम्बरं श्रुतेन भूयसा राजन् नकतेन यथा आमयं येनोपसृष्टात् पुरुषात् लोक उद्विजते वृषं न पुतस्तत्वशं कच्चेते चन्न भयात्मनः केरणं गिरिशप्रादुको धनदस्य द्वयाकृतं यज्जग्निवान् पुण्यजनान् प्रातृज्ञानित्यमर्षितः तं प्रसादय वत्सासो षण्णत्या प्रश्ययुक्तिभिः न यावन्मगतां तेज कुलं नोऽपि भविष्यति एवं स्वायम्भुवपौत्रम् अनुशास्य मनुध्रुवं तेनापि वन्दितः साकमृषिभिः स्वपुरं ययौ। इति श्रीमद्भागवत महापुराणे चतुर्थस्कन्धः अध एकादशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुणाधमकराज की जय।